శ్రీహరి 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 హరియను రెండక్షరములు హరించును పాతకముల నంబుజనాభ హరిని నామ మహత్యము హరి హరి పొగడంగ వశమ హరి శ్రీకృష్ణ హరి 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 कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनं समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गंगे गंगेति यो ब्रूयात् योजनानां शतैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गंगा गंगेति यन्नाम योजनानां शतेष्वपि स्थितैरुच्चारितं हन्ति पापं जन्मत्रयार्जितम् ब्रह्मस्वरूपोदये मध्याह्ने महेश्वरं सायञ्ध्याय सदा विष्णुत्रिमूर्तिश्च दिवाकरं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं कांचन सन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमां बृहस्पतिं यमकुन्दवृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं तं शुक्रं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तन्नमामि शनैश्चरम् अर्धगायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलासपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं त्वं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठे सुसमाहितः दिवावाय दिवारात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमुतलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवा ताः सर्वा प्रसवं यान्ति व्यासो ब्रूतेन संशयः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः श्रीमत्तुलस्यै नमः श्रीमत्तुलस्यै नमः श्रीमत्तुलस्यै नमः श्रीतुलसी प्रीतुलसी जयमुनियवे यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवताः यदग्रे सर्ववेदाश्च तुलसीं त्वां नमाम्यहं वृन्दा वृन्दावनी विश्वपूजिता विश्वपावनी पुष्पसारा नन्दिनी च तुलसी कृष्णजीवनी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती अन्नं ब्रह्मा रसो विष्णुः भोक्ता देवो महेश्वरः एवं संयुज्य भुञ्जानो दुष्टदोषैर्न लिप्यते भोजनकाले हरिनामस्मरण गोविन्द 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 अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना अगस्त्यं कुम्भकर्णं च समं च बडवानलम् आहारपरिणामार्थं स्मरामि च वृकोदरम् दीपं ज्योतिपरब्रह्मं दीपं सर्वतमोपहं दीपेन साध्यते सर्वं संध्यादीपं नमोऽस्तु ते दीपाय ब्रह्मरूपाय विष्णुरूपाय ते नमः रुद्ररूप नमस्तुभ्यं दीपरूप नमोऽस्तु ते इरुగు చల్లన పొరుగు చల్లన ఇంట్లో చల్లన తల్లి దీపలక్ష్మి लंकायां शांकरी देवी कामाक्षी कंचिकापुरी प्रद्युम्ने शृंखलादेवी चामुंडे क्रौंचपट्टने अलंपुरी जोगुलांबा श्रीशैले भ्रमरांबिका कोल्हापुरे महालक्ष्मी माहुर्ये एकवीरिका उज्जयिन्यां महंकाली पीठिकायां पुरुहूतिका ओड्यायां गिरिजादेवी माणिक्ये दाक्षवाटिका हरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरी ज्वालायां वैष्णवी देवी गया मांगल्यगौरिका वाराणस्यां विशालाक्षी काश्मीरे सरस्वती अष्टादश शक्तिपीठानि योगिनामपि दुर्लभं सायंकालं पठे नित्यं सर्वशत्रुविनाशनं सर्वदिव्यहरं रोगं सर्वसम्पत्करं शुभम् रामं स्कन्दं हनुमन्तं वैनतेयं मृकोदरं शयने स्मरे नित्यं दुःस्वप्नं तस्य नश्यति अगस्तिर्माधवश्चैव मुचुकुन्दो महाबलः कपिलो मुनिरस्तीकः पञ्चैते सुखसायिनः ओं माधवाय नमः ओं माधवाय नमः ओं माधवाय नमः।